अक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। मम गुरून् वावन्द्य अन्यान् विदुषः वावन्दित्वा यथामति त्वाप्रत्ययार्थः इति सूत्र त्वाप्रत्ययविषये समानकर्तृकयोः पूर्वकाले इति सूत्रमधिकृत्य ईषद् वच्मि। समानकर्तृकयोः पूर्वकाले इति इदं सूत्रम् अष्टाध्याय्यां तृतीयाध्यायस्य चतुर्थपादे 21तमं सूत्रं समानकर्तृकयोः पूर्वकाले इति पदच्छेदः द्विपदं सूत्रम्। समानौ कर्तारौ ययोः क्रिययोः समानकर्तृकौ तयोः समानकर्तृकयोः इति षष्ठीविभक्तिद्विवचनं सप्तमीविभक्तिद्विवचनं वा यतश्च निर्धारणम् इति सूत्रेण अत्र क्रियासमुदाये क्रियायाः पृथक्करणं क्रियते। क्रिययोः मध्ये पूर्वः कालः यस्य पूर्वकालः तस्मिन् पूर्वकाले इति बहुव्रीहि समासः। अत्र बहुव्रीहि समासस्वीकारे समानकर्तृकयोः इत्यत्र निर्धारण षष्ठीविभक्तिः अथवा निर्धारण सप्तमीविभक्तिः एव ज्ञापकम्। धातुसम्बन्धे प्रत्ययाः इति अधिकारे इदं सूत्रं पठितं। धातोः इति अधिक्रियते। विद्यमानात् इति पदस्य अध्याहारः कर्तव्यः। एवञ्च अस्य सूत्रस्य अर्थः इत्थं फलति। समानकर्तृकयोः क्रिययोः विद्यमानात् पूर्वकाले विद्यमानात् धातोः त्वाप्रत्ययः स्यात् इति। अयं त्वाप्रत्ययः भावे भवति। यद्यपि अयं कृत्प्रत्ययः कर्तरिकृत् इति सूत्रेण कर्तरिविहितः, किन्तु तुमर्थे से सेन से सेन कसेन कसे तुमर्थे से सेन से सेन कसेन कसे अध्यय अध्ययन कध्यय कध्ययन शध्यय शध्ययन तवै तवें तवेनः इति सूत्रेण बहवः प्रत्ययाः धातुभ्यः विहिताः सन्ति। तत्रापि ते च प्रत्ययाः धातोः विहिताः कृत्प्रत्ययाः एव। अतः कर्तरिकृत् इति सूत्रेण ते कर्तरि प्राप्नुवन्ति। एवं कर्तरि तेषां प्रत्ययत्वे सिद्धे तुमर्थे इति सूत्रकारैः उक्तत्वात् एते च प्रत्ययाः भावे भवन्ति इति ज्ञाप्यते। तुमर्थः भावः भवति। यतोहि तुम् इत्यत्र तुमुन् प्रत्यये अन्ते मान्तः अवशिष्यते। मान्तप्रत्ययानां कृन्मेजन्तः इति सूत्रेण अव्ययसंज्ञा विधीयते। अयं त्वाप्रत्ययोऽपि कृत्प्रत्ययः। एतदन्तात् प्रत्ययात् त्वातोसङ्कसुनः इत्यनेन अव्ययसंज्ञा विधीयते। अव्ययकृतो भावे इति वार्तिकाचार्यैः उक्तम्। अतः अयं प्रत्ययः भावे भवति। अव्ययकृतो भावे इति वार्तिकेन वा अथवा तुमर्थे इति सूत्रा तुमर्थे इति अनुवृत्य वा अस्य प्रत्ययस्य भावः अर्थः। यथा हलश्च इत्यादि सूत्रे भावः इत्यनेन सिद्धावस्थः उच्यते, तद्वत् अत्र भावः इत्यनेन सिद्धावस्थः न उच्यते, किन्तु साध्यावस्थः। लिङ्गसंख्याकारकान्वय अयोग्यः सः भावः। त्वाप्रत्ययस्य प्रकृतिः या सा क्रियान्तरस्य विशेषणं भवति। अस्य सूत्रस्य उदाहरणं तावत् भुक्त्वा व्रजति इति। अत्र भोजनरूपा एका क्रिया, व्रजनरूपा एका क्रिया, द्वयोः क्रिययोः पूर्वकालिकी क्रिया वर्तते भोजनरूपक्रिया। अतः भुजधातोः समानकर्तृकयोः पूर्वकाले इति सूत्रेण त्वाप्रत्यये कुत्वे भुक्त्वा व्रजति इति वाक्यम्। पूर्वकालिकात् भोजनात्
उत्तरकालिकं व्रजनम् इति शाब्दबोधः। अमीषां छात्राणां पूर्वं छात्रम् आनय इति वाक्यं श्रुत्वा छात्रसमुदायेषु यः आदौ छात्रः वर्तते सः आनीयते। तद्वत् प्रकृते स्नाति भुङ्क्ते पिबति व्रजति एतादृशस्थलेषु यः धातुः आदौ वर्तते तस्मादेव अयं त्वाप्रत्ययः भवति वा उत अन्तिमक्रियाबोधकधातोः प्राक् यावन्तः धातवः सन्ति तेभ्यः सर्वेभ्यः त्वाप्रत्ययः भवति वा इति विचार्यमाणे समानकर्तृकयोः इत्यत्र द्वित्वं न विवक्षितम् इति कृत्वा प्राक् यावत्यः क्रियाः सन्ति तद्बोधकाः यावन्तः धातवः तेभ्यः सर्वेभ्यः अपि अयं त्वाप्रत्ययः भवति। एवञ्च स्नात्वा भुक्त्वा पीत्वा व्रजति इति प्रयोगः। पूर्वकालिकात् स्नान भोजन पानोत्तरकालिकं व्रजनम् इति बोधः। इदानीं कश्चन प्रयोगः पूर्वं भुङ्क्ते ततो व्रजति इत्यत्र पूर्वकालिकक्रियाबोधकात् धातोः भुजधातोः त्वाप्रत्ययः कुतो न भवति इति शङ्का। अत्र उच्यते पूर्वशब्देनैव पूर्वत्वस्य उक्तत्वात् उक्तार्थानाम् अप्रयोगः इति न्यायेन पुनः तदर्थबोधनाय त्वाप्रत्ययः न भवति। अतः पूर्वं भुङ्क्ते ततो व्रजति इत्यत्र त्वाप्रत्ययः न भवति। तर्हि एतादृशः एव प्रयोगः अन्यः पूर्वं भुक्त्वा ततो व्रजति इति वर्तते। अत्र तु भुजधातोः त्वाप्रत्ययः श्रूयते इति चेत् अस्य अयमर्थः अत्र न क्रिययोः पूर्वापर्यं किन्तु कर्त्रोरेव। तेन अन्येभ्यः भोक्तृभ्यः पूर्वं भुक्त्वा पश्चात् व्रजति अन्येभ्यः भोक्तृभ्यः इति। अस्मिन् सूत्रे पूर्वकालत्वं व्यवहिताव्यवहित साधारणम्। व्यवधानस्य तात्पर्यबलेन व्यवस्था अत्र कर्तव्या। अत एव भुक्त्वा व्रजति इत्यत्र त्वाप्रत्ययः भवति। एवमेव अद्य भुक्त्वा श्वः व्रजति इत्यत्रापि त्वाप्रत्ययः भवति। इदानीं कर्ता त्वाप्रत्ययवाच्यः इति परिमळे अप्पयदीक्षिताः अभिप्रयन्ति। ओदनं भुक्त्वा अहं भोक्ष्ये इति कश्चन प्रयोगः। तेषाम् अयमाशयः भोक्ष्ये इत्यत्र भुजधातोः लृट्लकारः उत्तमपुरुष एकवचनम्। अनेन कर्ता उक्तः कर्म न उक्तम्। अतः अनुक्ते कर्मणि द्वितीया अनभिहिते कर्मणि द्वितीया ओदनशब्दात् द्वितीया विभक्तिः भवति। ओदनं पक्त्वा अहं भोक्ष्ये इति रूपम्। भोक्ष्ये इत्यत्र आख्यातेन कर्ता उक्तः। उक्ते कर्तरि अस्मशब्दात् प्रथमा विभक्तिः अहं भोक्ष्ये इति। इदानीम् अहं भोक्ष्ये इत्यत्र भोजनरूप भोक्ष्ये इति आख्यातेन भोजनरूपक्रियानिरूपितकर्ता उक्तः वर्तते। पाकरूपक्रियानिरूपितक्रियाश्रयकर्ता न उक्तः इति कृत्वा अस्मशब्दात् इदानीम् अनभिहिते इति सूत्रेण तृतीया विभक्तिः प्राप्नोति। अतः तद्वारणाय त्वाप्रत्ययस्य कर्ता वाच्यः इति वक्तव्यम्। यदि त्वाप्रत्ययेन कर्ता उच्यते तर्हि पक्त्वा इत्यत्र इदानीं पाकाश्रयस्य कर्तुः उक्तत्वात् त्वाप्रत्ययेन अस्मशब्दात् प्रथमा विभक्तिरेव भवति। तेन ओदनं पक्त्वा मया भोक्ष्ये इति न भवति। ओदनं पक्त्वा अहं भोक्ष्ये इत्येव प्रयोगः। अपि च ते महाभाष्यकारस्य
उदाहरणमपि तत्र प्रयच्छन्ति। प्रासादे आस्ते इति। प्रसीदन्ति अस्मिन् इति विग्रहे प्र इति उपसर्गपूर्वक सद् धातोः अधिकरणे घञ् प्रत्ययः प्रासादः इति भवति। इदानीम् आस्ते इत्यत्र आख्यातस्य कर्ता अर्थः। आस्ते इत्यनेन अधिकरणं न उक्तम्, अतः अनभिहिते अधिकरणे सप्तमी विभक्ति अधिकरणसंज्ञायां सप्तमी विभक्तिः भवति। तेन प्रासादे इत्यत्र सप्तमी सिद्ध्यति। यद्यपि प्रासादे इत्यत्र प्रसीदन्ति अस्मिन् इत्यनेन अधिकरणे घञ् प्रत्ययः कृतः, किन्तु आस्ते इत्यत्र आसनरूपक्रियायाः आश्रयः एव उक्तः, न तु प्रसदनरूपक्रियायाः अधिकरणम् इति उक्त्वा तत्र अनभिहिते अधिकरणे सप्तमी भाष्यकारैः साधिता इति ते वदन्ति। यद्यपि सूत्रात् तस्य वाच्यत्वं त्वाप्रत्ययस्य कर्तृवाच्यत्वं नैव लभ्यते। यदि त्वाप्रत्ययस्य वाच्यत्वं स्यात् तर्हि समानकर्तरि पूर्वकाले इत्येव पाणिनिः सूत्रं कुर्यात्, तथा तु सूत्रं नैव दृश्यते। अत्र अस्माभिः वैयाकरणैः किं समाधीयते इत्युक्ते, भोक्षे इत्यत्र प्रधानरूपक्रिया वर्तते, तत्र कर्ता उक्तः। प्रधानरूपक्रिया निरूपित क्रियायाः कर्तुः उक्तत्वात् गौणरूपक्रियायाः कर्तापि उक्तः एव इति कृत्वा अत्र पुनः अस्मशब्दात् तृतीया विभक्तेः प्रसक्तिः नास्ति। अतएव वाक्यपदीये भर्तृहरिणा एवमुक्तं, प्रधानेतरयोर्यत्र द्रव्यस्य क्रिययोः पृथक् शक्तिर्गुणाश्रया तत्र प्रधानम् अनुरुध्यते इति। एवमेव प्रधानविषया शक्तिः प्रत्ययेनाभिधीयते, यदा गुणे तदा तद्वत् अनुक्तापि प्रतीयते इति च। यदि त्वाप्रत्ययस्य कर्तृवाचकत्वं स्वीक्रियते तर्हि पक्त्वा ओदनः मया भुज्यते इति कर्मणि स्थले त्वाप्रत्ययस्य इदानीं कर्मवाचकत्वं स्वीकर्तव्यं भवति। यतोहि भुज्यते इत्यत्र कर्मणि अयं लकारः, आख्यातेन कर्म उक्तम्, अतः उक्ते कर्मणि ओदनशब्दात् प्रथमा विभक्तिः, ओदनः भुज्यते इति। कर्ता न उक्तः, अनुक्ते कर्मणि अनुक्ते कर्तरि अस्मशब्दात् तृतीया, ओदनः मया भुज्यते इति। इदानीं त्वाप्रत्ययनिरूपित कर्मत्वं यदि न उक्तं तर्हि ओदनशब्दात् द्वितीया विभक्तिः प्राप्नोति। अतः तद्वारणाय त्वाप्रत्ययस्य कर्मार्थः इति वक्तव्यं। कर्मार्थत्वे तु तेषां मते त्वाप्रत्ययेन कर्म उक्तमिति कृत्वा ओदनशब्दात् प्रथमा विभक्तिः भवति इति। त्वाप्रत्ययस्य न केवलं कर्ता वाच्यः अपि तु कर्म अपि वाच्यम् इति वक्तव्यं भवति। अत्र अस्माकं मते तु भुज्यते इति प्रधानरूपक्रिया वर्तते, तत्र कर्म उक्तम्, अतः अप्रधानमपि कर्म उक्तमिति कृत्वा ओदनशब्दात् प्रथमा विभक्तिः एव भवति। यदि गौणक्रिया निरूपित कर्मणः विवक्षा क्रियते तदानीं पक्त्वा ओदनं भुज्यते इति प्रयोगः अपि इष्टः इति क्वचित् व्याख्याने दृश्यते। त्वाप्रत्ययस्य प्रयोजनं
समासे अने पूर्वे क्तो ल्यप् इत्यनेन ल्यबादेशः अपि भवति। तेन अधीत्य प्रपठ्य इत्यादीनि रूपाणि सिद्ध्यन्ति। इदानीं पूर्वकालिकी या क्रिया वर्तते तद्बोधकात् धातोः त्वा प्रत्ययः भवति इति पूर्वमुक्तम्। कश्चन प्रयोगः नेत्रं निमील्य हसति मुखं व्यादाय स्वपिति इति। अत्र नेत्रं निमील्य स्वपिति नेत्रं निमील्य हसति इत्यत्र हासक्रियायाः प्राक् नेत्रस्य निमीलनं नास्ति, आदौ हासक्रिया वर्तते, तदनन्तरं नेत्रनिमीलनरूपक्रिया। इदानीं नेत्रनिमीलनस्य पूर्वकालीनत्व अभावात् कथम् अत्र त्वाप्रत्ययस्य प्रसक्तिः इति शङ्का। अत्र उच्यते हासोत्तरकालेपि नेत्रनिमीलनस्य अनुवर्तनात् पूर्वकालेपि सा क्रिया आसीत्, अतः तदाश्रित्य त्वाप्रत्ययः ततः ल्यबादेशे नेत्रं निमील्य हसति मुखं व्यादाय सुपिति इत्येवं प्रयोगाः सिद्ध्यन्ति इति उक्तम्। एवमेव ईश्वरः सर्वं व्याप्य वर्तते इति प्रयोगोऽपि एवमेव साधितः। गीतायां मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते इति श्लोकः पठ्यते। एवमेव श्रीशैलशिखरं दृष्ट्वा पुनर्जन्म न विद्यते इति प्रयोगः वर्तते। यद्यपि अत्र एकैव क्रिया वर्तते, क्रियान्तरत्व क्रियायाः क्रियाबोधक धातोः अभावात् अत्र त्वाप्रत्ययः कथम् इति प्रश्ने सति अत्र एवं समाहितं। मामुपेत्य इत्यत्र स्थितस्य इति अध्यारः कर्तव्यः इति। मामुपेत्य स्थितस्य तु कौन्तेय पुनर्जन्म न विद्यते इति पदमध्याहृत्य अस्य साधुत्वं वक्तव्यम् इति अस्य साधुत्वम् उक्तं वर्तते। इत्येतावत् उक्त्वा अहं मम वाक्यार्थमत्र उपसंहरामि। धन्यवादः। एवं एवं अन्तिमक्रियामादाय अन्तिमक्रिया प्रधानक्रिया, अन्याः याः क्रियाः सन्ति ताः गुणीभूताः। तत्र या क्रिया आदौ वर्तते तिङन्तवाच्य क्रिया, नाम तिङन्तेनैव इति नास्ति, तत्र कृदन्तमपि स्वीकर्तुं शक्यते। तुमुन् भावे भवति। अव्ययकृतो भावे इति वार्तिकेन क्रियार्थायां क्रियायां तुमुन्नलो क्रियायां क्रियार्थायाम् एवं एवं पुनः क्रियाग्रहणम्
एवम् एवम् हम्म हम्म प्रधानक्रिया निरूपित पूर्वत्वम् तत्तु सर्वेषां धातूनां वर्तते इति कृत्वा सर्वत्र त्वा प्रत्ययः युज्यते। किन्तु तिङन्तेन विधीयमाना क्रिया प्रधानभूता वर्तते। पुनः अत्र अवान्तरक्रियाः भवन्तु, चिन्ता नास्ति, किन्तु एतानि सर्वाण्यपि प्रधानक्रियायाः विशेषणान्येव भवन्ति खलु। इदानीं स्नात्वा पीत्वा स्नात्वा भुक्त्वा व्रजति, नाम भुक्त्वा स्नात्वा व्रजति, पीत्वा स्नात्वा व्रजति। व्रजति इति क्रिया प्रधानभूतक्रिया। तत्र यानि विशेषणानि भवन्ति तत्र तु पूर्वापर्यत्वम् अस्ति चेदपि त्वाप्रत्यययोग्यता तत्र अस्त्येव। एवम् सत्यम्। इदानीं क्रियापदं किं भवति? भुङ्क्ते, पिबति, व्रजति, अथवा लिखति, पठति, व्रजति। अत्र याः क्रियाः सन्ति तत्र पूर्वस्मिन् काले विद्यमानाः याः क्रियाः सन्ति तद्वाचकात् धातोः क्त्वा प्रत्ययः भवति। तत्र यावत्यः क्रियाः वा भवन्तु। भवतु, तत्र कोऽपि क्लेशः नास्ति खलु। इदानीं स्नाति, पिबति, व्रजति इति अस्ति। स्नानक्रिया प्रथमक्रिया, स्नात्वा। स्नात्वा भुङ्क्ते व्रजति इति तु न भवति। भुक्त्वा स्नात्वा नाम क्रियाया आदौ अस्ति, नाम तिङन्तरूपक्रिया प्रधानरूपक्रिया, तत्र इमानि विशेषणानि भवन्ति। तत्र या क्रिया आदौ कृता एवम् हम्म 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 भुक्त्वा व्रजन्तम् आह्वयति इत्यत्र भुक्त्वा यः व्रजनं व्रजति तत्र समानकर्तृकत्वम् अस्ति खलु। हम्म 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 तत्र शत्रुप्रत्यय क्रिया निरूपितत्वं तत् स्वीकृत्य पूर्वकालिकत्वं वक्तव्यम्। तत्र तिङन्तत्वेन विधीयमानैव क्रिया इदानीं तत्र मामुपेत्य तु कौन्तेय इत्यत्र स्थितस्य इति अध्यारं कृत्वा अन्वयः कृतः। मया
पीत्वा भुक्त्वा व्रजति इत्यत्र तु व्रजति इति तिङन्तम् अस्ति इति कृत्वा तथा उच्यते। अस्ति तदानीं तत्र अन्वयः। आह्वानक्रियायाम् अन्यः कर्ता खलु। भुक्त्वा व्रजन्तं व्रजन्तं भुक्त्वा व्रजन्तम् अन्यः आह्वयते इति खलु। हा हम्म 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 तदानीम् आह्वयति। एवं